ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मा भवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारः ॐ शान्ति शान्ति शान्तिः शीशाम्यास्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तशीर्षाध्यायः सहनौ यशः सहनौ ब्रह्मवक्षसं अदातस्सकुंहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिद्यौतिकमधिविद्यमधिप्रजमध्यात्मम् तामहासकुंहिता इत्यासक्ष्यते पदादिलोकम् प्रकृतिपूर्वरूपम् द्यौरुत्तररूपम् आकाशसन्निः वायुसन्धानम् इत्यदिलोकम् अदादिज्योतिषम् अग्निपूर्वरूपम् आदित्योत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यदिज्योतिषम् अचादिविद्यम् आचार्यपूर्वरूपम् अन्वेवासुत्तररूपम् विद्यासन्धिः प्रवचनरुं सन्धानम् इत्यदिविद्यम् अथादिप्रजम् मातापूर्वरूपम् विलोकररूपम् प्रजासन्धिः प्रजननरुं सन्धानम् इत्यदिप्रजम् अदाध्यात्मम् अदरागणपूर्वरूपम् उत्तरागणरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासकुंजिताः य एवमेतामहासकुंजिता व्याख्याताभेद सन्धीयते वसुभिः ब्रह्मवक्षसेनान्नाद्येन स्वर्गेण लोकेन यस्कन्धसां वृषभो विश्वरूपः सन्धोऽभ्यो मध्यः सम्भवोः समेन्द्रो मेधया शृणोतु अमुदस्य देवधारणो भूयासं शरीरं मे विचक्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विस्कुर्वन् ब्रह्मणकोशोऽपि मेधया विहितः श्रुतं मे गोपाय आपदन्ते वितन्वाना कुर्वाणासीरमात्मनः वासागुंसि मम कावच्च अन्नमाने च सर्वदा तदो मे श्रियमावह रोमसां पशुभिः सह स्वाहा आवायन्तु ब्रह्मचारिणः स्वाहा यशो जनेशानि स्वाहा प्रेयान्वत्यदोषानि स्वाहा तन्वावह प्रविशानि स्वाहा समावह प्रविश स्वाहा तस्मिन् सहस्रशाखे निवरातं वयुमृधे स्वाहा यदा प्रवदायन्ते यदा माह अभद्रम् एवं मां ब्रह्मचारिणः आदरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमावाहि प्रमापद्यस्व भूर्भुवः सुवरिति वा एतान् तिस्रो व्याहृदयः
भूरि दिवा अग्निः ध्रुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा सर्वाणि ज्योतिषंसि महीयन्ते भूरि दिवा ऋषः मुख इति सामानि सुवरिति यजुर्वंसि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरि वै प्राणः भुव इत्यपाणः सुवरितिर्व्यानः स्वः इत्यन्नः अन्नेन वाव सर्वे प्राणा महीयन्ते कावायेना सहस्रस्वदुत्ताम् सहस्रस्वदक्रोया हृदयः गायो वेद सवेद ब्रह्म सर्वेस्मै देवा भविमा वहन्ति स येषोऽन्तर्हृदयः आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः मन्दरेण कालुके येषस्तनमवपदं कृते क्षेन्द्रयोनिः यत्रासौ येषान्तो विवर्तते व्योमशीर्षकाले भूरित्यग्नौ प्रवितिष्ठति भुव इति वायुः सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पतिः सत्यस्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणानामं आनन्दं शान्तिसमतममतम् इति प्राचीनयोग्योपास्व दिव्यन्तरिक्षं ज्योतिषोपान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतयः आकाशमात्मा इत्यविबोधम् अटाध्यात्मं प्राणो ज्ञानो बाणोदानः समानः चक्षुश्रोत्रं मनोवाक्त्वस्कर्मभागं सद्वस्नावास्ति मध्या एतदतिविधाय ऋषिरवोचते पान्थं वाचिरकं सर्वं पान्तेनैव पान्तव्यस्पृणोति ओमिति ब्रह्म ओमितीकं सर्वम् ओमित्येतदनुद्रिति आत्मवाक्यो श्रावयेद्याश्रावयन्ति ओमिति सामानि जायन्ति ओं सोमिति सत्राणि सपुंसन्ति ओमित्यद्वर्यो प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मयोपाप्नोति स्वाध्याय प्रवचनेश सत्यञ्च स्वाध्याय प्रवचनेश तपस्य स्वाध्याय प्रवचनेश समस्य स्वाध्याय प्रवचनेश समस्य स्वाध्याय प्रवचनेश अग्नयस्य स्वाध्याय प्रवचनेश अग्निहोत्रस्य स्वाध्याय प्रवचनेश अग्नयस्य स्वाध्याय प्रवचनेश मानुषस्य स्वाध्याय प्रवचनेश प्रजास्य स्वाध्याय प्रवचनेश प्रजनस्य स्वाध्याय प्रवचनेश प्रजातिस्य स्वाध्याय प्रवचनेश सत्यमिति सत्यवचाराधीरः तपैति तपोनित्यपौरुषिः स्वाध्याय प्रवचने येवेति नामो बौद्धल्यः तद्धितमस्तद्धितमः अहं वृक्षस्य रेरिव कीर्तिवृक्षञ्जिरेरिव ऊर्ध्वपवित्रो वाजिनीमस्तमदास्मि त्रिविधपुंसवत्सरं सुमेधा अपदोक्षितः इति कृशङ्गोर्वेदानुवचनं वेदमनुजाचार्योन्देवासिनमनुवास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं तनमादृत्य प्रजानन्दं माव्यवसेत्सीः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं
भूतवान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्यानि कर्माणि तानि देवि दर्भाणि नोति दर्भाणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नोति दर्भाणि एके शास्त्रयासंसो ब्राह्मणाः एतां प्रयासनेन प्रस्वपितव्यं श्रद्धया देयम् अश्रद्धया देयम् प्रिया देयम् प्रिया देयम् प्रिया देयम् संविदा देयम् अतयनिते कर्मविचिकित्सा भावृत्तविचिकित्सा भास्यात् एतत्र ब्राह्मणाः संहर्षिणः युक्ता आयुक्ताः अलक्ष्या धर्मकामास्युः यदा ते तत्रवर्तेरन् तदा तत्र वर्तेताः अदाप्याख्यातेषु एतत्र ब्राह्मणाः संहर्षिणः युक्ता आयुक्ताः अलक्ष्या धर्मकामास्युः यदा ते तेषु वर्तेरन् तदा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदो मनिषते एतदनुशासनम् एवमुपादितव्यम् एवं चैतन्यवाच्यम् तन्नो मित्रः संवर्णः तन्नो भवद्वर्यमान् तन्न इन्द्रो बृहस्पतिः त्वामेव प्रत्यक्षं ब्रह्मावादिशम् प्रथमवादिशम् सत्यमवादिशम् तन्वामावीर तद्भक्तारमावीर आवीर्मा आवीर